श्री गणेशाय नमः। आध्यात्मिक से संबंधित वीडियो देखने के लिए हमारे YouTube चैनल को सब्सक्राइब करें। ओम श्री गणेशाय नमः। अथ श्री नवग्रह कवचम। ब्रह्मोवाच शिरो मे पातु मार्तांडो कपालं रोहिणीपति मुखः मंगारकः पातु कंठश्च शशिनंदनः बुद्धिं जीवः सदा पातु हृदयं भृगुनंदनः जठरञ्च शनिः पातु जिह्वायां मे दितिनंदनः पादो केतुः सदा पातु वाराह सर्वांगमेव च तिथयो वष्टो दिशः पान्तु नक्षत्राणि वपुः सदा अंशो राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिंगं सदा पान्तु सर्वे ग्रहा शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतामरक्षो पठेद् यस्तु भक्त्या स प्रयतः शुद्धि स चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां शूरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बध्यो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापे प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखे शैर्यसमन्विता काकवन्द्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहपत्या जीववत्सा कवचस्य प्रसादतः शिरो मे पातु मार्तांडो कपालं रोहिणीपति मुखः मंगारकः पातु कंठश्च शशिनंदनः बुद्धिं जीवः सदा पातु हृदयं भृगुनंदनः जठरञ्च शनिः पातु जिह्वायां मे दितिनंदनः पादो केतुः सदा पातु वाराह सर्वांगमेव च तिथयो वष्टो दिशः पान्तु नक्षत्राणि वपुः सदा अंशो राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिंगं सदा पान्तु सर्वे ग्रहा शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतामरक्षो पठेद् यस्तु भक्त्या स प्रयतः शुद्धि स चिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां शूरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बध्यो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते
ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापे प्रमुच्येत कवचस्य च धारणात्। नारीवामभुजे धृत्वा सुखे शैर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत्। बहपत्या जीववत्सा कवचस्य प्रसादतः। शिरो मे पातु मार्ताण्डो कपालं रोहिणीपति मुखः मङ्गारकः पातु कण्ठश्च शशिनन्दनः। बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः। जठरञ्च शनिः पातु जिह्वायां मे दितिनन्दनः। पादो केतुः सदा पातु वाराः सर्वाङ्गमेव च। तिथयोऽष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा। अंशो राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदाः। अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम्। एतामरक्षो पठेद् यस्तु भक्त्या स प्रयतः शुद्धि। स चिरायुः सुखी पुत्री रणे च विजयी भवेत्। अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यां सुरूपां सुमनोहरां। रोगी रोगात् प्रमुच्येत बध्यो मुच्येत बन्धनात्। जले स्थले चान्तरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्यासुरापानं स्तेयं गुरुवङ्गनागमः सर्वपापे प्रमुच्येत कवचस्य च धारणात्। नारीवामभुजे धृत्वा सुखे शैर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत्। बहपत्या जीववत्सा कवचस्य प्रसादतः। ॐ श्री नवग्रह कवचं सम्पूर्णम्।